उद्भूतं यदा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। श्रीदक्षिणामूर्तये मम चित्रं नायाति इदं मम चित्रं श्रीदक्षिणामूर्तये। शब्दः श्रूयते खलु? आम्। यस्यैव स्फुरणं बीजस्यान्तरिवाङ्गुरो जगदिदं प्राङ्निर्विकल्पं पुनः देशकालकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा योगश्रितान् यत्साक्षात्कारात् भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। नानाछिद्रघटोदरस्थितमहादीपप्रभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिर्गम्यते जानामीति तमेव भान्तमनुभात्यैतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। अग्रे देहं प्राणमपीन्द्रियाण्यपि चलां च शून्यं विदुः स्त्रीबालास्त्वमास्त्वादिभिः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशो माया समाच्छादना सन्मार्गकरणो यो भूत्पुमान् प्रागस्वाप्तमिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बाल्यादिषु अपि जागृतादिषु तथा सर्वास्वस्थास्वपि व्यावृत्ता स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां योगया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जाग्रति वा येष पुरुषो मायापरिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। भूरम्भांस्यनलो निलोम्बरमहर्नाथो हिमांशुः पुमान् इत्यात्मकमिदं यस्यैव मूर्तिष्ठकम् नान्यत्किञ्चन विद्यते यस्मात् परस्मात् विभोः तस्मै श्रीगुरुमूर्तये नमः। सर्वात्मत्वमिदं स्फुटीकृतमिदं तेनादवश्यं स्तवे तेनास्य श्रवणात् ध्यानात् संकीर्तनात् सर्वात्मत्वविमहाविभूतिसहितं स्यादीश्वरत्वं सिद्ध्ये तत्पुनरष्टधा परिणतम् ऐश्वर्यमव्याहतं वटविटव समीपे भूमिभागे निखण्डं सकलं ज्ञानदाता त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं मरणदुःखं नमामि। ओम नमो भगवते तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। अस्मद्रूपसमाविष्टः स्वात्मनात्मनिवारणे शिवः करोतु निजया नमः शक्त्या ततात्मने चिदाकाशमये स्वाङ्गे विश्वालेख्य विधायिने
सर्वाद्भुतोद्भव भुवे नमो विषमचक्षुषे। ये घटादीनां कथं भगवन् 35 जी 35तमः। जी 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 तस्मात् घटः स्वात्मना स्वमात्मानम् अवगच्छन् अवस्थितः। अत्र यथा सिद्धान्तिनः अस्मदादिभिः घटे जडादिषु अज्ञातज्ञत्व आरोप्यते। वह श्रूयते। जी जी श्रूयते श्रूयते। तो घटः न तो आत्मानं जानाति न तो आत्मव्यतिरिक्तान् जानाति, तदत्र निराकृतम्। एक निमिष, तन्निरस्तं शैवे दिवाकर जी, वो कुछ शैवे चल रहा है पीछे बैकग्राउंड में, बंद करेंगे? कः शैवे शैवे शैवतन्त्रेषु सर्वं चिदात्मकं वर्तते। शिवः जी एव चित्यात्मकः चिदात्मकः सन् जी विश्वादि पृथिव्यादि आकारान् बिभर्ति। तेषु तेषु आकारेषु सत्ता भवति, चित्ता भवति, चित्ता भवति। तो अतएव चित्त चिति ऐक्य अनुरोधात् जी घटाः स्वम् आत्मानम् अवगच्छन् स्थितः। तत्र हेतुः यत् घटे ज्ञानादिसम्बन्धः वर्तते, क्रियादिसम्बन्धः वर्तते। यतोहि घटः किं करोति, जलानयनादि स्वव्यापारं व्यापारम् एव जानाति, और भवनादि कर्तृत्वं व्यापारं मम व्यापारः नास्ति इति घटे ज्ञानं भवति। अतएव ज्ञानेच्छा क्रियादि सम्पर्कः घटादिषु सदैव वर्तते। जी एतेषाम् अनेन भव्यः तान्त्रिक आगमोक्ता उपासनाः तान्त्रिकं सिद्धान्तं यन्त्रविग्रहादौ भगवतः सन्निधिः तत्सर्वम् अनेन येषां मते जी सिद्ध्यति, समर्थ्यते। अत्र आगमिकत्वात् किञ्चित् इहापि तर्कप्रतिष्ठानात् इति वर्तते। तर्कस्य अत्र गतिः नास्ति। जी अतर्क्याः अत्र गुरुमूलत्वात् आगमानाम् आगमो हि नाम गुरुपरंपरया यत् ज्ञानं प्राप्यते। कथम? ठीक है। तो तत्र शिष्येन बुभुत्सुभिः स्वपार्श्वात् किमपि न योजनीयं भवति। जी देवी भागवते अपि लिखितं यतो अभेदे भेदः भेदे अभेदः इत्यत्र परमेश्वरस्य प्रभावेण एव भवति। जी तत् परमेश्वरस्य कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः। तत्सर्वं यद्भवति यत्किमपि घटति तत् तर्केण व्यवस्थापयितुं न शक्यते। अत एव आगमे रहस्यागमेषु ये दीक्षिताः सन्ति जी तेभ्यः घटे और तत्पर्याये यन्त्रविग्रहादौ यद्वा गुरोः पादुकासु अपि ये बुद्धिः वर्तते, चैतन्यबुद्धिः क्रियते। पञ्चदशीकारेण अपि अत्र समर्थितम्। जी पंचदश्यां लिखितं यद् बसी कुद्दालादीनाम् अर्चनया अपि यत् सम्पूर्णं कार्यं सिद्ध्यति, तो सम्पूर्णं विश्वात्मनः आराधनया किं किं न भविष्यति। कथं? जी तो अत्र घटः स्वात्मानं जानाति इत्यत्र कस्य अभिप्रतिपत्तिः? क्यों महाराज? प्रतिपत्तिर्नाम श्रीचरणा इति एवम् उपदिशन्ति, तर्हि प्रतिपत्तिर्नास्ति दिवाकर आगमिकानां। महाभागा, दिवाकर महाभागा, दिवाकर दत्त जी, न न दिवाकर दत्त, देवेंद्र महाभागा, देवेंद्र जी। मैक् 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 अच्छा, म्यूट् वर्तते। ऑन क्रियतां किञ्चिदेषां मतं श्रोष्यामः तावत्। उसमें नीचे जब दबाएंगे ना, नीचे माइक का एक चित्र आता है, देखिए। उस चित्र पर क्लिक करना है, दबाना है एक बार। एक माइक का चित्र कटा हुआ आता है ना, उस पर एक बार दबाइए।
नहीं हुआ। माइक का चित्र आ रहा है, एक बार ऐसे टच करेंगे तो माइक का चित्र आ रहा है, उसको एक बार दबाइए। नहीं आ रहा है। तो ये कर्मकाण्डादौ ये घटः नाम यत् कुलघटस्यापि उपलक्षणं वर्तते। जी कुलघटं तो कुलघटेऽपि चैतन्यम् आधीयते। येभ्यः जी पठ्यते आवाहनादिसमये जी। कलशस्य मुखे विष्णु कंठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये अत्रगणा स्मृताः। मातृगणाः कुक्षौ तु जी सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदादृगादीनि सर्वाणि कलशे समाश्रिताः भवन्ति तेनैव घटादौ चैतन्य जडत्वं निरस्यते। तत्र तु भवन्तु इत्यर्थे खलु क्रियते श्रीचरणात्, आयान् समायान्तु इति खलु। नहीं इति एवं सर्वे घटः कलशे समायान्तु। कुलघटः युष्मत् इति युष्मत् संबोधनेन संबुध्यते संबोध्यते। हम्म, उत्पन्नोऽसि देवदानव किं मध्यमाने महोदधौ उत्पन्नोऽसि ततो कुंभः विष्णुना विधृतः करे। ते कुंभः घटः वा ये त्वं त्वं पदा त्वङ्कारास्पदेन त्वं युष्मद् प्रत्ययेन परम्परा संबोध्यते। सागरोत्पन्ने विष्णुना वितृतः करे पूजितः हाँ, सर्वदेवैश्च पांचजन्य नमोस्तुते। पांचजन्य घट तत्र वर्तते। देवदानव संवादे मध्यमाने महोदधौ उत्पन्नोऽसि युष्मद् अर्थात द्वितीय उत्तम उत्तम स्तोत्रं क्रियते। उत्तम पुरुषत्व द्वितीय युष्मद् जी प्रत्ययेन जी जी। संबोध्यते तस्य चैतन्यम् अस्माभिः तो तेनैव घटादीनां तत्र ईक्षत्यादि अधिकरणम् अधिकृत्य पृथिव्यादिषु अपि अन्तर्यामितया अत्र अन्तर्यामितया ईश्वरः प्रविष्टः इति न स्वीक्रियते। तथापि जी घटे रहस्यागमे घटस्य घटे शिवत्वव्याप्तिं विना किमपि न सेत्स्यति। कुलघटं प्रणमेत क्वचित् क्षीरपूर्णघटं प्रणमेत एवं कुलाचाराणाम् अपि सिद्धिः तर्ह्येव भवति यदि घटे अज्ञत्वा अतज्ञत्वं निरस्यते। जी तो एतावता चतुस्त्रिंशत् पर्यन्तं घटस्य स्वम् आत्मानम् अवगच्छन् अवस्थितः इति घटे चित्तायाः आधानं कृतम् आधानं न कृतं चित्ता भवति घटेऽपि इति एतावता स्थापितम्। तदैक्यात् तच्चक्षुषैव प्रक्रिया चेत् कथं स्थिताः तथा शिवस्य सर्गाद्वा प्रक्रियायास्तथात्मनः अन्धादेरन्यदृष्ट्यात्र घटः किं प्रथते न चेत् शिवत्वस्य तथा व्यक्तिर्घटस्इच्छा तथास्ति वा इच्छावत्वमनेनैव न्यायेनास्य निजां क्रियाम् अनिच्छुर्करोति एवं यत एवास्ति निर्वृतिः। इदानीम् अस्य घटस्य उपलब्धिः प्रमा कथं भवति इत्यत्र एनम् अधिकृत्य पञ्चत्रिंशत् सप्तत्रिंशता श्लोकाः प्रवृत्ताः सन्ति। सर्वत्र घटस्य एकस्यैव चैतन्यस्य सत्त्वात् अन्धादेरपि प्रत्यक्षं स्यात्। यदि चैतन्यं घटे घटे चैतन्यं वस्तुनिष्ठं चैतन्यं जी तो तर्हि चक्षु यथा चक्षुष्मताः चक्षुष्मतो दृष्ट्या घटादीनि प्रतीयन्ते प्रत्यक्षं भवन्ति तथैव अन्धादे अपि स्यात्। आदिना बाधित बधिरत्वात् बधिरत्वविशिष्टस्य अन्यश्रवणेन्द्रियेण शाब्दप्रत्यक्षं बोध्यम्। घटः घटप्रत्यक्षं किं न प्रथते कथं न भवति उत्तरमाह शिवत्वेसि शिवत्वस्य जी परमशिवः स्वयमेव आत्मानं तथा व्यनक्ति तेन अन्धस्य घटप्रत्यक्षं न भवति चक्षुष्मतश्च भवत्येव विकल्पमाह घटस्य इति। अत्र शिव एव स्वात् घटाद्याकारेण स्फुरति इति अस्य
किम् अस्य प्रत्युत्तरं दीयते। यदि घटः स्वयम् आत्मानम् अवगच्छन् तिष्ठति, इच्छाज्ञानक्रियावान् घटः तेन सह ऐक्यात् प्रत्यक्षस्य प्रक्रिया चक्षुषा चेत् कथं केन कारणेन स्थिताः अवरुद्धाः। तस्य शिवस्य सर्गात् सृष्ट्याः हेतुना ऐक्यात् आत्मनश्च विषयैः साहित्यात् प्रक्रियायाः विषयप्रत्यक्षादौ सिद्धिर्भवति। तो परमशिवः एव स्वयमेव आत्मानं तथा व्यनक्ति, येन अंधस्य घट प्रत्यक्षं न भवति, चक्षुर्मतश्च भवत्येव। विकल्पम घटे तत्र वस्तुगत्या घटस्य प्रत्यक्षे चक्षुरादि इन्द्रियाणि सन्ति, कारणानि सन्ति, तेषाम् अभावे अंधादीनां न भवति। विकल्पमाह अथवा पक्षांतरे घटो यतस्य ज्ञाने इच्छा प्रकृतिं मास्ते तेन तस्यैव ईदृशी इच्छा येन अंधस्य न चाक्षुषं प्रत्यक्षं घटस्य। द्वितीयाः उक्तिः, प्रथमा तु प्रसिद्धा उक्तिः तत्र कर्णापाठवात्। कथं? कर्णापाठवात् घटादीनां प्रत्यक्षं न भवति, किन्तु द्वितीया उक्तिः अत्र यतोहि घटे चित्या अधिष्ठिते घटे चैतन्ये अधिष्ठिते ज्ञानेच्छा क्रिया संबंधात् शक्तिमत्ता अपि यथावत् भवति। अतएव घट एव अंधं स्वात्मानं न प्रत्यक्षं कारयति, चक्षुष्मन्तं तु कारयति। स्पष्टं? जी। नानिवृत्तौ प्रवर्तेत स्फुटे ज्ञानक्रिये स्थिते कर्म प्रभवणत्वात् तत् प्रभुत्वम् अवधार्यते। स्वेच्छा कर्म विमर्शेन स्वेच्छा कर्मत्वमादृतं सर्वे पदार्थरूपेण सामान्येन अर्थवत्तया व्यापका विपदिश्यन्ते स्वकार्य व्यापनादयः व्यापनादथ यदि ते न स्वयं ग्राह्या गृह्यन्ते नैव चक्षुषा। अपरा युक्तिः दीयते, यदा इच्छावान् तदा क्रियां करोति, अनिच्छो इच्छारहितः निजां स्वेन निष्पाद्यमानां क्रियां व्यापारं न करोति। यतो हि शिवेन शिवविग्रहत्वात् शिवघटादीन् एकत्वात् चित्वैक्यत्वात् शिवः घटादीन् व्याप्नोति। अतएव शिवस्य यथा शिवस्य ज्ञानेच्छा क्रियाः सन्ति, तस्मै कदाचित् स्वात्मानं प्रकटीकरोति, कदाचित् स्वात्मानं तिरोदधाति। एवं ताः शिवत्वगुणाः शिवस्य ये गुणाः सन्ति तेऽपि घटादौ उपतिष्ठन्ति, घटादौ आयान्ति। एवं स्वेच्छा कर्म विमर्शेन स्वेच्छा कर्मत्वमादृतं सर्वे पदार्थरूपेण सामान्येन अर्थवत्तया। सर्वे पदार्थरूपेण सामान्येन अर्थवत्तया घटेपि स्वेच्छया आत्मनः ज्ञापकत्वम् आत्मनः तिरोधायकत्वं तत्सर्वं घटस्यैव इच्छा। अर्थात घटतत्वान्तरवर्ती घटे घटाद्याकारेण शिवस्य घटादेरवा इच्छावत्वम्। शिव एव तथा घटाद्याकारेण आकारं बिभ्रन् स्वात्मानम् अंधं प्रति तिरोदधाति, चक्षुमन्तं प्रति आविष्करोति। व्यापका विपदिश्यन्ते स्वकार्य व्यापनादया यदि ते न स्वयं ग्राह्या गृह्यन्ते नैव चक्षुषा। पदार्थेषु ग्राहकता शक्तिः एका कश्चित् अत्र ज्ञानक्रिययोः स्पष्टतया वर्तमानत्वेपि अनिर्वृत्तौ कर्मोन्मुख्याभावे सति कश्चित् पुरुषः न प्रवर्तेत कर्म कर्तुम् इति शेषः। कर्म प्रभवणत्वात् प्रभवति यस्मादिति प्रभवणं कारणं करणे ल्युट् कर्मणः प्रभवणं
तस्य भावस्तत्त्वं तस्मात् कर्मणो हेतुत्वात्। तत्प्रवृत्तं कर्मणः स्वामित्वम् अवधार्यते निश्चीयते स्वेच्छाया तथा च क्रियमाणस्य कर्मण इत्युभयोः विमर्शः। अवबोधः अवबोधस्तेन स्वेच्छाकर्मत्वम् उभयमपि आदृतं समाद्रियते जनैः इति शेषः। बाह्य अवयवयोगात् तदनन्तरवियोगदा घटो गृहीतः सकल इति न स्यात् प्रमा क्वचित्। एवं चक्षुरादि इंद्रिय संयोगे यदि पदार्थानां ग्राहकत्वम् अस्माभिः ग्राहकत्व शक्ति अस्माभिः न स्वीक्रियते येषां किञ्चित् अंशमात्रम् एव प्रतीतिः स्यात्। तो येषां मते ग्राहकत्वं वस्तुनिष्ठं ग्राहकत्वं भवति। घटादीनां या ग्राहकत्वशक्तिः तस्याः प्रभावेण घटादीनां पटो गृहीतः सकल इति न स्यात् प्रमा क्वचित्। तो पटस्य एकदेशमात्रं स्थित्वा सर्वं पटं गृहीतम् इति प्रमा न स्यात्। अतएव वस्तूनि घटादौ पटादौ ग्राहकत्वशक्तिः नितराम् अपरिहार्य। तृतीया स्वेच्छकर्मत्वमपि आदृतं समाद्रियते जनैरिति शेषः। अस्मिन् विचित्रभावावरणे अनन्तव्यवहरणे जगति सर्वे समस्तपदार्थाः सामान्येन पदार्थरूपेण पदार्थत्वेन घटपटादिकाः अग्रे पठ्यताम्। पदार्थरूपेण घटपटादिकाः कुत्र दृश्यते? 240तमः। सर्वज्ञत्वम् अप्रवेशात् व्यवधानादियोगतः न चान्यावयवत्वेन तदन्येषु अनुमानता न च अन्यावयवैः सार्धं सम्बन्धग्रहणं पुरा तस्मात् नानेन गृह्यन्ते प्रत्यक्षेण कदाचन। पटस्य सर्वस्मिन्नपि अवयवे एतावता एकैव प्रकरणम् अस्ति। सर्वज्ञत्वम् अप्रवेशात् व्यवधानादियोगतः न चान्या अवयवत्वेन तदन्येषु अनुमानता। ये पुरा यत् प्रोक्तं यत् यदि पदार्थे ग्राह्यता पदार्थे ग्राहकता शक्तिः न स्वीक्रियते, पदार्थे घटादौ घटः जानाति इत्येय आकारा या ग्राह्यता शक्तिः भवति, सा ग्राह्यता शक्तिः यदि अस्मदादिभिः न स्वीक्रियते तर्हि सर्वज्ञत्वम् अप्रवेशात् व्यवधानादियोगतः। यदि सर्वज्ञत्वस्य प्रवेशः न भविष्यति, सर्वज्ञः परमेश्वरः तावत् परिच्छिन्ने देशं न व्याप्तः न स्यात्। व्यवधानादियोगतः चक्षुरादि अन्यत् किमपि पटादि अन्तर्वर्ती चक्षुः विषयेन्द्रिय सन्निकर्षजन्य प्रमायाः कश्चित् व्यवधानं भवति। यथा ज्योतिमान्द्यम् इत्यादि अल्पप्रकाशत्वादि मान्द्येन तत् व्यवधानेन तेषां योगेन न चान्यावयवत्वेन तदन्येषु अनुमानता। अन्यवयवत्वेन चक्षुरादीनां सन्निकर्षात् तदन्तः तस्य पटस्य अभ्यन्तरे अवियोगः विशिष्टो योगः वियोगः वैशिष्ट्यं च संयोग संयुक्त समवायादिना न वियोगो अवियोगः कथं सन्निकर्षाभावः न अवियोगः सन्निकर्षाभावः तस्मात् संपूर्णः घटो ज्ञातो मया इति प्रमा यथार्थानुभवः क्वचित् कदापि कस्मिन्नपि घटे कस्मिन्नपि पटे न स्यात्। इदानीं घटादिषु ग्राहकता शक्तेः कल्पनाया विना अस्य मते घटादिषु ये पटादीनां संपूर्णं ज्ञानं न स्यात्।
जी। सम्पूर्णः पटो मया ज्ञातं मया सम्पूर्णः पटः मया ज्ञातः इति प्रमा भवति। यथार्थानुभवः कदापि कस्मिन्नपि पटे न स्यात्, एवं विधा प्रमा न स्यात्। कथं न स्यात्? यदि सन्निकर्षाभाव एव स्यात् कारणं। सन्निकर्षाभावः न चान्या अवयवैः सार्धं सवबन्धग्रहणं पुरा संबंध सम्बन्धग्रहणं। संबंधग्रहणं पुरा तस्मात् नान्येन गृह्यन्ते प्रत्यक्षेण कदाचन। पटस् तत्पुस्तकात् श्रीचरणः तत्र जी किञ्चित् बृहत् मया कृतं वर्तते स्क्रीन् मध्ये, हाँ हाँ अत्रैव पठितुं शक्यते। पुस्तके बहु अल्पम् अक्षरं स्यात्, अच्छा अच्छा। सौकर्यं स्यात् अत्र स्क्रीन् मध्ये पठने। तत्र किं करणीयं? नहीं, मैं केवलम् उच्यते पुस्तकम् अत्रापि वर्तते स्क्रीन् मध्ये, यदि सौकर्यं स्यात् हाँ हाँ बृहदक्षरैः पठितुम् अत्र उपयोक्तुं शक्यते इति उच्यते। हाँ, अच्छा अच्छा। तस्मात् अन्येन प्रत्यक्षेण कारणेन अप्रत्यक्षा अवयवा न गृह्यन्ते न ज्ञायन्ते। एतत् सर्वम् आलोच्य इदं विमृश्यतां विचार्यतां निश्चयतां यत् भिन्नभिन्नेषु स्थानेषु भिन्नभिन्नज्ञानशालिनी एषा पुरोवर्णिता संवित् ज्ञानम् अस्ति इति शेषः। तत्संस्थान एव तज्ज्ञाना संविदेशा विमृश्यतां तत्स्थान एव तज्ज्ञाना संविदेशा विमृश्यतां न न च चाप्यस्यास्त्यनुमानेन परेषां ग्रहणं क्वचित्। उचितम्। धूमात् तत्र गृहीतं किं सामान्यं नैव गृह्यते। गृह्यते। अगृह्यात्वस्य अगृह्यत्वात् तस्य तदा विशेषे दूरतैव ते देशोऽपि न गृहीतोऽत्र धूमले धूमलेखानुरूपतः। यदु स्पष्टं भवति। चिद्रूपस्य एकत्वानङ्गीकारे पदार्थानां प्रत्यक्ष प्रमानुपत्तिम् अनुपपत्ति। जी जी, अनुपपत्ति। अनुपपत्तिं प्रदर्श्य इदानीम् अनुमानेनापि तेषां ग्राह्यत्वा सिद्धिः दर्शयति। जी यद् धूमादि लक्षणेन वह्निग्रहणं यत् अनुमानं भवति तेनापि अत्र पदार्थानाम् अनुमानेन अपि कस्मिंश्चिदपि देशे काले च ग्रहणं नास्ति। यद्वा परेषाम् एकत्वानि अनङ्गीकर्तॄणां मते ननु भवतैव निगद्यतां पर्वतो वह्निमान् धूमात् इति अनुमितौ ज्ञानं तत्र जायते। व्याप्य लक्षणं वर्तते, कारणं नहि। पर्वतो सम्यक् वह्निमान् धूमात्, ये धूमात् इति अस्ति। पदम् इति वाक्यं शुद्धम् अशुद्धं वा? सम्यक् अस्ति। पर्वतो वह्निमान् धूमात्। धूमात् का लक्षणात्। जी, धूमात् हेतोः। अच्छा, धूमाद् हेतुः जी इत्यनुमितौ कस्य ज्ञानं जायते भवतः? वह्निसामान्यस्य तद्विशेषस्य वा? जी। नाद्यः सामान्यस्य ज्ञानं न भवति। वह्निविशेषस्य प्रत्यक्षेण अनुमानेन वा ज्ञानासम्भवात्। जी वह्निसामान्यस्य ज्ञानं न भवति येषां मते। तदाह सामान्यं नैव गृह्यते ज्ञायते। तत्र हेतुमाह तस्य सामान्यस्य अग्राह्यत्वात् अज्ञेयत्वात् निर्गुणत्वेन नापि द्वितीयः विशेषज्ञानस्य सामान्यज्ञानपूर्वकत्वात् तदाह विशेषे दूरतैव ते इति। अच्छा। येषां मतेऽपि वन्यादि धूमादि प्रमायाः गुणजन्यत्वनियमः वर्तते। एवं सामान्ये कोऽपि गुणः नास्ति विशेषेऽपि नास्ति। अद्रव्यत्वात्। अच्छा, ननु अतः साध्यसामान्यस्य स्पष्टं एवं तेषां। ननु सम्यक् अस्ति। साध्यसामान्यस्य तद्विशेषस्य वा ज्ञानं नावश्यकीयम्। अपि आवश्यकं।
नावश्यक ज्ञानं नावश्यकम् अपि तु हेतुसम्बन्धेन पक्षेण साध्यसम्बन्धस्य पक्षस्यैव अनुमा क्रियता इति चेत् साध्यसामान्यस्य विशेषस्य वा ज्ञानम् आवश्यकं नास्ति, किन्तु हेतुसम्बन्धेन पक्षेण साध्यसम्बन्धस्य पक्षस्यैव अनुमा क्रियता इति चेत् जी सम्यक्। तत्र उत्तर इति देशोऽपि इति धूमलेखानुरूपतः अविच्छिन्न अविच्छिन्न मूल धूमलेखा संबद्धतया देशोऽपि वन्य संबंध यत्र यत्र वन्य तत्र तत्र धूमः इति अनुमाने वन्य संबंध प्रदेशोऽपि वन्य संबद्ध प्रदेशोऽपि अत्र अनुमाने निगृहीतः न जिज्ञास्या तत्र हेतुमाह न चापि इति धूमलेखा इति दूरस्थे निम्न प्रदेशे अत्यंत सूक्ष्मे वो वा तिष्ठति तत्र अग्नेर्निश्चयो अत्रापि ये तडागादौ अपि अस्य अतिव्याप्तिः वर्तते धूमलेखायाः तडागे भी धूमलेखा भवति ग्रीष्मकाले धूमेन व्यापिता तस्य किं भवत् भवेद अग्निमयो खिलः तद् बुध्न्याौ अवयवैर्वा तेऽपि यान्ति ऊर्ध्वतां क्षणात् बुधनैतैर्न च सम्बन्धः कदाचित् चक्षुषो भवेत् संबंधो ग्रहकाले तु चोर्ध्वा अवयवैर्भवेत् वह्नेर्दूरदरस्थित्या एतावतानेन वह्ने पदार्थे ग्राहकता शक्तिं विना ग्रहणं न भविष्यति इति साधयितुं प्रत्यक्षम् अपि अस्वीकृतम् अनुमानम् अपि अस्वीकृतम् धूमेन व्याप्तः स्यात् सह संपूर्णो देशो अग्निव्याप्तः स्यात् न चेद न च ईदृगस्ति संपूर्णः देशः अग्निव्याप्तः स्यात् एक क्वचित् एवम् अपि भवति यदि सर्वः संपूर्णो देशः अग्निव्याप्तः कथं भगवान् तत्र धूमः न भवति जी इत्युक्ते पक्षसम्बन्धः अनुमेयः इति चेत् वह्निः न अनुमेयः वह्निः अनुमेयश्चेत् सामान्येन वा विशेषेण वा इति प्रश्नः पूर्वमासीत् अपरमपि अनुमानम् अत्र विद्यते मया एव मूह्यते यदि सम्पूर्णे देशे अग्निः वर्तते अग्निव्याप्तः स्यात् तर्हि धूमः न भवति सर्वेषु हसन्तिकादौ इदानीं सर्वेपि अंगाराः प्रज्वलिताः अग्निना व्याप्ताः सन्ति तर्हि धूमः न भवति यावत् धूमः जायते तावत् कस्मिंश्चित् देशमात्रे एव वह्निः वर्तते इति अनुमानं भवति कथम् महाभाग अत्र च तथा अत्र एतेषां विवक्षा तु वह्निविशेषः वह्निसामान्यं वा नानुमीयते वह्नेः पक्षसम्बन्धमात्रम् अनुमीयते इत्युच्यते तच पक्षसम्बन्धः कीदृशः इति न भवति न ज्ञायते नावगम्यते इति इदानीम् अस्माभिः इत्युक्ते पूर्वपक्षिभिः उच्यते एवं वक्तुं न शक्यते तत्रापि संशयस्य अनुवर्तिष्यमाणत्वात् धूमलेखां दृष्ट्वा एतावता ननु अत्र प्रत्या अस्य किं वर्तते कौण्टर् आर्ग्युमेण्ट् इति नामधेय वादिनः ननु महाभूत आकाशस्थ धूमेन वह्ने सम्बन्धलेखः निम्नप्रदेशे यतो धूमोत्तिष्ठति तत्र तद्बुधना अवयवैः धूमस्य अधो विद्यमान
अवयवैः सम्बन्धो अस्ति अस्त्येव। अस्ति एव चेत् तो येषां मते संपूर्णो व्याप्तिः स्यात् तत् न दृश्यते न दृश्यते तथा धूमस्य अधो विद्यमानस्य अवयवैः सम्बन्धो अस्ति एव निम्नदेशे यतो धूम उत्तिष्ठति तत्र तद्बुद्ध्या अवयवैः वह्नेः सम्बन्धलेशः तत्सम्बन्धः अस्ति एव तस्मात् अधस्तात् सम्बद्धाः धूम अवयवाः अपि ऊर्ध्वतां यान्ति तस्माद् यत्र सम्बन्धः भावः तुष्यतु दुर्जनन्यायेन च यदि धूमस्य ऊर्ध्वादारभ्य अधस्तात् व्याप्त्या संबंधो गृह्येतापि ततोपि तैः धूमा अवयवैः चक्षुषा बुधुनः अत्र स्थितः सम्बन्धः चक्षुषः बुधुनः सम्बन्धः कदाचिदपि न चापि वह्निजनकः काष्ठेष्वेव हि दर्शनात् अतएव यत्र वह्निर्भास्वात् नो धूमिता अत्र तु सन्निधानात् अधाग्नेश्च चुल्यादे सन्निधिर्न किं धूमेन जन्यते ज्ञानं वह्निरत्रेति ते यदि कुत्र ते अन्यत्र दृष्टत्वात् तद्दृष्टेर अग्निदृष्टता अत्रेति धर्मिताकस्य पर्वतादौ समस्तके अत्र यदि दुर्जनदोषन्यायेन यदि सम्बन्धः मन्यते अधस्थितः सम्बन्धः कदाचित् दूरत्वात् न भवेत् आसन्नैव यत्र यत्र धूमः तत्र तत्र वह्नि अत्र तत्र इति पदस्य आसक्ति सम्बन्धः स्यात् कथम् सन्निकर्षः यत्र धूमः तत्र वह्नि अत्र साक्षात् तत्रैव नहीं किन्तु तत्सन्निकटं कदाचित् कदापि दूरत्वात् न भवेत् एकस्मिन् पर्वतः वह्निमान् एकस्मिन् पर्वते धूमादि लक्षणेन अन्यत्र पर्वतः वह्निमान् इति प्रमाणं भवति अनुमानं न भवति तो अत्र अधस्थितः सम्बन्धः कदाचित् कदापि दूरत्वात् न भवेत् वह्नेः सम्बन्धो नास्ति यतो हि वह्नेः स्थितिर्दूरतर निम्नप्रदेशेऽपि धूमस्य चोर्ध्वोत्तरप्रदेशे ये च धूमावयवा वह्निना श्लिष्टाः तेषु वह्निश्लिष्टेषु धूमावयवेषु अलक्ष्यता चक्षुषा तत्सम्बन्धः किञ्चित् उपरि क्रियतां तत्सम्बन्धः भावः तस्माद् व्याप्तिरसम्भवः अत्र येषां मते धूमस्य अवयवा वह्निना श्लिष्टाः तेषु ये वह्नि यावत् धूमस्य अवयवा यावत् वह्निना श्लिष्यन्ते तावत् अंगारा एव दृश्यन्ते कथं वह्निश्लिष्टा धूमा अवयवा एव अंगाराः खलु विस्फुलिङ्गाः इति पदवाच्या भवन्मध्ये किम् अस्ति कथं भवति समाधानम् चिन्तयितुं क्लेशः वर्तते धूमे वह्निश्लेष्ट धूमावयवेषु वह्निश्लिष्टेषु इत्युक्ते धूमावयवाः एव मुख्याः तत्र वह्निश्लेषः इत्युक्ते धूम एव दृश्यते तत्र वह्निश्लेषः केवलम् उष्णतानुभवादेव भवति अतः अङ्गाराः न सन्ति अंगाराः न दृश्यन्ते धूमा अवयवेषु अलक्ष्यता चक्षुषा तत्सम्बन्धः भावः अच्छा तो अंगारा न दृश्यन्ते नो चेत चक्षुषा तत्सम्बन्धः नूनं स्यात् तस्माद् व्याप्तिरसम्भवा
धूमाग्न्योर्मध्ये जनकजनकसम्बन्धोऽपि न संभो भवीति। तृतीयः एतत् सर्वम् अनेन मतान्तरे यत् घटादौ ग्राहकत्वशक्तिनिवारणाय मतान्तराणां युक्तया एकैकं कृत्वा तेषां निराकरणं क्रियते। धूमाग्नयोर्मध्ये जन्यजनकसम्बन्धोऽपि न संभो भवीति। धूमस्य काष्ठेषु एव आर्द्र ईन्धनेषु एव दर्शनात्। ये पुरा मया एव पूर्वं प्रोक्तं मया। अतएव यत्र ज्वलदङ्गारादौ वह्निभास्वान् अत्र तु धूमिता धूमस्य सत्ता नो नास्ति। ननु अग्नेः सन्निधानात् जन्यजनकभावस्तयोरिति चेत् चुल्यादेरपि सन्निधिः नास्ति अस्त्येव इत्यर्थः। तेन चुल्लीवह्न्योरपि जन्यजनकसम्बन्धः आपतेत्। यदि ते धूमेन हेतुना अत्र पर्वते वह्निः इति ज्ञानं जन्यते उत्पाद्यते तर्हि वक्तव्यम् अत्र भवतैव यत् ते ईदृशं ज्ञानं कुत्र जन्यते। अन्यत्र चत्वरगोष्ठमहानसादौ धूमेन सह अग्नेर्दृष्टत्वात् तद्दृष्टेः तेन दर्शनेन अग्निदृष्टता पर्वते कथमापतिष्यति। अन्यच्च अत्र वह्नि इति ज्ञाने इति ज्ञाने अत्र इति पदेन कस्य धर्मिता गृह्यते। को नाम धर्मी। ये अत्र वह्नि इति पदं पंक्तिः किं वर्तते तत्र पदं स्यात्। यत्र यत्र वह्नि तत्र तत्र धूमः। अत्र वह्नेः वह्निधूम्रयोः जन्यजनकत्वं खण्ड्यते। कस्य धर्मिता गृह्यते। कूनाम धर्मी भवता मन्यते। यदि समस्तके संपूर्णे समस्त एव समस्तकः स्वार्थे कन् समस्तकः सामस्त्यस्य अग्रहणा अदृष्टे धर्मिता कुतः। तत्र सामस्त्यं नास्ति। अस्य अग्रहणेन अदृष्टेः तेन धर्मिता न भवति। दृष्टश्चेत् सर्वघटवत् तदङ्गस्य अग्निदर्शनम्। स्वार्थानुमानं चेत् नैवं चेत् न शब्दैरन्तरे स्थितम् अग्निरेषो अत्र धूमो वा दर्शयेत् न हि अदर्शने। स्वार्थानुमानं त्र्यवयवः भवति। त्र्यवयवः स्वार्थानुमानं त्र्यवयवः परार्थये परार्थानुमाने भेदः अवयवभेदः वर्तते। केचन त्रयः अवयवाः इति मन्यन्ते। ये कन् प्रत्ययः स्वार्थे वर्तते। जी। तत् सामस्तस्य अग्रहणात्। यतोहि समस्तं वह्नि इत्यादीनां ग्रहणं न भवति। धूमादीनाम् अदृष्टे धर्मिता कुतः। दृष्टश्चेत् सर्वघटवत् तदङ्गस्याग्निदर्शनम्। यदि समस्तके संपूर्णे समस्त एव समस्तकः स्वार्थे कन् पर्वतादौ इति कथ्यते तदयुक्तम्। तत् सामस्त्यस्य समस्तस्य भावः सामस्त्यं गुणवचन ब्राह्मणादिभ्यः कर्मणि शय इति भावे शयतस्य संपूर्णत्वस्य अग्रहणात् ज्ञान अज्ञानात् अदर्शनात् इत्यर्थः। अदृष्टे पर्वतांशे धर्मिता कुतः। यदि च घटवत् सर्वाङ्गीणतया दृष्टः पर्वतः तदा तत्संश्लिष्टस्य अग्निरपि प्रत्यक्षं जातम् एव इति नावश्यकत्वम् अनुमायाः। अनुमानस्य एवम् उपर्युक्तप्रणालिकया स्वार्थानुमानं न चेत् अंतरे स्वस्य हृदि स्थितम् अवगतं अत्र धूम एष अग्नि इत्याकारकं ज्ञानं
परं परार्थानुमानाय न दर्शयेत्। परार्थानुमाने किं भविष्यति? अतिव्याप्ति इत्यादिकं भविष्यति। तडागमहनसादौ अतिव्याप्तिः। अत्र स्वयम् अदर्शनात् इत्येव हेतुः। एतावत् एवं रीत्या स्वयमेव एतदनुमानं स्वार्थं प्रदर्शयितुं न शक्नोति, तर्हि अन्यं कथं तदनुमानं दर्शयेत्? आम्, अत्रापि क्वापि वा स्तीह कल्पना कल्पनैव तत् न चा अग्रह्यत्वा दूरदेशे न चापि किं वर्तते एवम् ऊर्ध्वप्रणालिकया स्वार्थानुमानं न चेत् अन्तरे स्वस्य हृदि स्थितम् अवगतं यत्र धूम एष अग्निः इत्याकारकं ज्ञानं परं परार्थानुमानाय न दर्शयेत् स्वयम् अदर्शनात्। तदाह यदर्शने न दर्शयेदिति ननु एष अग्निः अत्र एषः इति व्यवहाराय उच्यत इति चेत् एष अग्निः तर्हि अत्र एष इति पदेन सूच्यमानं ज्ञानं कथं जनयेत्? कथं जातं? यतोहि कस्यचिद् अपि वस्तुनः उत्पत्तौ करणत्वे करणज्ञाने जाते कर्तृपेक्षा कर्तृत्वे च ज्ञाते कर्तृज्ञानस्य अपेक्षा भवति। तदैव जनकत्वं जन्यजनकत्वम् अपि धूमवह्नेः जन्यजनकत्वम् अत्र अस्वीकृतम्। एक 50तमः जी 54 जातं 55 सामस्त्यम् अग्निरेषोऽत्र धूमो वा दर्शयेत् न हि अदर्शने। यदि स्वार्थानुमानं स्यात् स्वार्थानुमानं नैव चेत् शब्देरन्तरे स्थितम् अग्निरेषो अत्र धूमो वा दर्शयेत् न अदर्शने। तो यत्र धूमः एष अग्निः यदि स्वार्थानुमानं न भवति तत्र अन्यस्मै दर्शयितुं न शक्नोति। एष इत्यपदिश्येत तद्ज्ञानं जन्यते कथं? करणत्वे कर्तृपेक्षा कर्तृत्वे तदपेक्षता। एष इत्युपदिश्यते यत् एष अग्निः इत्यादि यत् एष अग्नि इत्यपि उपदिश्येत अवदिश्येत। तस्मात् सामर्थ्यात् गणति जातम् दर्शयेत् नैयदर्शने। ये स्वार्थानुमानम् अत्र न भवति, अतः सब अन्यान् दर्शयितुं न शक्नोति इत्यस्य अभिप्रायः सोमानन्दपादस्य। येष इत्युपदिश्येत तज्ज्ञानं जनयेत् कथं? करणत्वे कर्तृपेक्षा कर्तृत्वे तदपेक्षता वर्णेषु तत्रापेक्ष्यत्वे जनकत्वं व्यवस्थितं तच्च यद्विषयं ज्ञानं तज्जन्यं तस्य दृष्टवत्। जन्यजनकत्वभावे अपरा युक्तिः दीयते। एष यत् इत्यु उपदिश्येत वा? टीकायां किमस्ति? अपदिश्येत। खट् 50तमस्य टीकायां नास्ति। अस्य टीका एव नास्ति। भवतां प्रत्यामपि अपदिश्येत एव लिखितः। एष इत्य उपदिश्येत तज्ज्ञानं जनयेत् कथं?
करणत्वे कर्तृपेक्षा कर्तृत्वे तदपेक्षता ज्ञानस्य उत्पत्तौ कर्तृपेक्षा ज्ञानस्य जन्यजनकत्वं यदि जन्यते तर्हि तस्य जनकः कश्चित् अपदिश्येत भवितव्यः। इत्येव शिचरणः अयं बघून अपदिश्येत इति अत्र अर्थात् पाठभेदः तद् सवय अन्यस्मिन् ग्रन्थेपि अपदेशय अपदिश्येत इत्येव वर्तते। अपदिश्येत अपदिश्येत नाम अन्यथा अन्यथा ज्ञापयेत् जी अन्यथा ज्ञापनम् अपदेशः एष इत्यपदिश्येत। अपदिश्येत तज्ज्ञानं जनयेत् कथं करणत्वे कर्तृपेक्षा कर्तृत्वे कर्तृत्वे तदपेक्षते तदपेक्षता कर्तृत्वे तद वह्नेषु तत्रापेक्षत्वे जनकत्वं व्यवस्थितं यच्च तद् यद्विषयं ज्ञानं तज्जन्यं तस्य दृष्टवत् तु स्पष्टम् धूमाद् अग्निप्रदीदिश्च न चायं नियमस्थितः कक्षभूर्जात् कक्षभूर्जात् निजो वह्निः कक्षभूर् गुहाकारे ज्वलन् गृहे कक्षभूर्ज कक्षभूर्ज आदिजः कक्षभूर्जः आदिजः वह्निः कक्षभूर्जा भूर्जात् भूर्जादजो वह्निर्गुहाकारी ज्वलन्गृहे महान्तं धूममुत्पाद्य तत्कालं वारिणा हतः कक्षः भूर्जः कक्षः तृणपुञ्जविशेषः भूर्जः प्रसिद्धं वृक्षविशेषत्वतो भूर्जपत्रं यस्मान् निर्गच्छति भोजपत्र इति नाम्ने जी भूर्जः एतादृग्भ्यः हेतुभ्यो जायमानो वह्निर्यदा गुहाकारे गृहे भ्राष्ट्रे ज्वलन् वारिणोपशमितो भवति तदा तत्र भाष्ट्रे केवलं धूम एव उत्तिष्ठत दृश्यते न वह्निप्राप्तिः न तु वह्निकणिकापि लभ्यते तस्मात् उक्तदृष्टान्तात् तद्व्यपदेशे धूमादग्निप्रतीतिरिति सिद्धान्ते तो अत्र ये प्रमा एवं विधा कथं न भवति यत् यदि किञ्चित् कालं यावत् दृश्यते यावत् धूमः दृश्यते तावद् वह्निः अस्ति यदानीं धूमदर्शनं न भवति तदानीं वह्निः नास्ति अतएव तत्र नातिव्याप्तिः कक्षः भूर्जः गुहा भ्राष्ट्रादो वारिणा उपशमितो वह्निः यत्र केवलं धूम एव उत्तिष्ठते न वह्निप्राप्तिः यत्र एवं विधापि प्रमा भवितुं शक्नोति यत् तदानीं यदानीं वह्निः यावत् वह्निः भवति तावत् धूम्रः पश्चात् प्रशमिते वह्नौ धूमः अपि न दृश्यते यावत् तत्र धूमः दृश्यते तावत् तु वह्निः मन्तव्यः उष्णतादि गुणाः तदानीं गुणाः भवन्ति एव न तु वह्निकणिकापि लभ्यते तस्मात् उक्तदृष्टान्तात् येहापि वह्निकणिका तु लभ्यते वह्निकणिका भस्मादौ प्रच्छन्ना वह्निकणिका लभ्यते तस्मात् उक्तदृष्टान्तात् तद्व्यपदेशे धूमादग्निप्रतीतिरिति सिद्धान्ते ते अस्ति धूमादग्निप्रतीतिरिति सिद्धान्तं मन्यमानस्य तव तत्र भ्राष्ट्रे वह्निप्राप्तिर्भवितव्या भ्राष्ट्रं नाम यत्र ये फर्नेस् इति फर्नेस् आङ्ग्लभाषायां फर्नेस् इति पर्यायः तत्र भ्राष्ट्रे परितः किं नामधेय आवृतं भवति एका कश्चित् ततः धूमादि निर्गमनाय कश्चित् ये भवति यत्र धान्यादीनि भर्ज्यन्ते भ्राष्ट्रं इति नामधेय तत्र अनेन कक्षभूर्जा थजो वह्निः तत्र या वह्निः भवति तत्र वारिणा यदानीं वह्निः निर्वाप्यते तदानीमपि धूमः दृश्यते अनेन कारणेन वह्निः धूम्रयोः जन्यजनकत्वं नास्ति इति अनेन प्रतिज्ञातम् यदि दुर्जनत्वन्यायेन अपि न स्वीकृतम् कथं न स्वीकृतं यतोहि घटादौ ग्राहकशक्तिः साधितव्या एतयैव दिशा दूष्यं स्वभावाद् यमसंशयं स्वभावात्
परानुमाने पक्षादो धर्मादेर्भेद्यभेदिता। एतयैव दिशा आत्मानं न विनिवेदयेत् न प्रकटयति तत्र हेतुमः वीक्षति। आत्मना तथा तेन यत्र यत्र वह्निः तत्र तत्र धूमः, यत्र यत्र धूम्रः तत्र धूम्रं, तत्र तत्र यत्र यत्र धूमः तत्र तत्र वह्निः इति अनुमानम् अनेन असत्कृतम्। सोमानन्दपादेन तेन रूपेण विनीतवत् विशेषेण नीतवत् अपनीतवत् निलीनवत् वीक्ष्य दृष्ट्वा आत्मानं स्वयं न विनिवेदयेत्। एतयैव दशा धूमं स्वभावाद्यमशं संशयं परानुमाने पक्षादो धर्मादेर्भेद्यभेदिता। अनुमानस्य अन्यथा अन्यैर्दूषणा प्रविधीयते अवस्था देशकालानाम् इत्यादिभिः उदाहरितैः। एतयैव दिशा एवमेव नैयायिकरीत्या व्याप्ति अनुमानयोर्खण्डनं कृत्वा अनेन चार्वाक और बौद्धानां स्वभावादीनाम् अपि आदीनामपि खण्डनं कृतं सोमानन्दपादेन। यत्र वृक्षः अशिंशपा किमपि अग्निरुष्णो जलं शीतं समस्पर्शस्तथानिलः केनेदं चित्रितं तस्मात् स्वभावात् तद्व्यवस्थितिः। बौद्धानां मतम् एतत्। चार्वाकाणां बौद्धानां च अग्निः उष्णं भवति, जलं शीतलं भवति, संस्पर्शः वायुः भवति, तत् ये विचित्रं केन केन चित्रितं स्वभावात् तद्व्यवस्थितिः। एष स्वभावतः एव। ये त्रिधा भवन्ति मे नास्तिकेषु कालः स्वभावः नियतिः यदृच्छा इति वादिनः। स्वभाववादिनः अपि किं भवति नास्तिका एव मन्तव्यम्। वृक्षः शिंशपा इति एके ज्ञानयोः ऐक्ये सति चैतन्यं स्वीकृत्य तयोरैक्यं ऐक्यं न सिद्ध्यति। यतो हि वृक्षत्वं शिंशपात्वं भिन्नं धर्मतः भिन्नं धर्मम्। भिन्नधर्मौ वृक्षत्वशिंशपात्वधर्मौ परस्पर भिन्नौ तयोः धर्मिणौ तयोर्तादात्म्यं न सिद्ध्यति। परार्थानुमान पक्षे धर्मे शिंशपात्वे या भेद्यभेदिता भेदः वर्तते तस्य वृक्षस्य अनुमापकत्वम् अन्यथा संदिग्ध साध्यवान् पक्षः तर्कसंग्रहे अनुमाने तस्मिन् आदिना सपक्ष विपक्षौ ज्ञेयौ धर्मादे अयं वृक्षः शिंशपात्वात् इत्याकारकानुमाने शिंशपात्वादेः भेद्यभेदिता भेद्यस्य वृक्षत्वस्य भेदिता भेदिनो भावः अनुपापकता सा अन्यथा मत्सिद्धान्तास्वीकारे अन्यैः वैयाकरणैः दोषः प्रविधीयते क्रियते। यथोक्तम् अनुमाने दोषमुद्भावयता भर्तृहरिणा। येषां मते न्याय सिद्धांते तो न सत्कृतम् न खंडितम्। अवस्था देशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिर अतिदुर्लभः। देशकालानाम् अवस्थायाः भेद अवस्था देशकालानाम् अवस्था देशस्य कालस्य कालानां च देशानां च भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन सिद्धिर्न भवति इति भर्तृहरिमतम्। ज्ञातम्?
अवस्थादेशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन आसु अवस्थासु शक्तिषु भिन्नासु देशकालानाम् अवस्था देशकालादिभेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिर्न भवति। दुर्लभानां क्वचित् कदाचित् भवेदेव अपवादरूपेण, किन्तु साधारणतया न भवति। यत्र देशे च काले च प्रवृत्तिस्तत्र संगमः तत्रैव व्यवहारित्व सम्बन्धान्तरता यतः न चापि स्थिरभावानां क्वाप्यस्ति व्यभिचारिता सूर्यप्रकाशकः क्वापि देशे काले अन्यथा भवेत्। तो एतावता भिन्नासु शक्तिषु देशकालादि भेदात् एव भावानाम् अनुमानेन सिद्धिर्न भवति, किन्तु न चापि स्थिरभावानां क्वापि अस्ति व्यभिचारिता। तत्र स्थिरभावेषु अस्य व्यभिचारः नास्ति, अनुमानेन भावानां सिद्धिर्भवति। सूर्यप्रकाशकः इति देशे काले वा अन्यथा न भवति। तद्वैरर्थाः प्रतीयन्ते सर्वत्रैवं क्वनिष्ठयः स्फुटादर्थप्रतीतिश्चेत् व्यज्यते तैः क्व निर्णयः। अयम् अभिप्रायः स्फुटस्तु नित्यः सार्वत्रिकः। वैयाकरणानां मते स्फुटं विहाय परमार्थतया न किमपि तत्त्वान्तरं स्वीक्रियते अद्वैतवादित्वात्। यदि स्फुटात् भिन्नः कश्चित् पदार्थः स्यात् तदा तं पदार्थम् अर्थप्रतीतिः स्यात्। पदार्थम् अर्थप्रतीतिः स्यात् प्रत्ययेयं प्रत्ययप्रतीतिमानयोर्भिन्नत्वात्। न चेत्थं भवन्मते तस्मादर्थः प्रत्यय एव न स्यात्। अयमर्थः प्रत्याययेत् शब्दः। अस्मन्मते तु स एव निर्वृत्तचिद्विभुः आत्मानं प्रत्यय प्रतीयमानादि नानारूपैराविष्करोति स्वातन्त्र्येण, तस्मात् सर्वं समञ्जसं भवति। अत्र स्फुटादर्थप्रतीतिः अपि अनेन असत्कृतम्। यत् तद् अर्थः श्रोतॄणां बुद्ध्यादौ अर्थस्फुटं जनयित्वा अर्थस्य प्रतीतिं करोति कारयति इत्यपि मतम् अनेन असत्कृतम्। येषां हेतुः सर्वव्यापकस्य परमेश्वरस्य एव प्रतीति प्रत्यय और इत्यादि आकारेण एक एव परमेश्वरः स्फुरति इति एतावता खट्पञ्चाशत्तमे श्लोके मीमांसितं भवति। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे। ओम नमो भगवते तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। द्वैत महाभागाः कुशलिनः सन्ति। ईश्वर तदा इदानीम् अत्र विद्यापीठे किमपि कार्यमासीत् तत् विलम्बः जातः।